ॐ नमो भगवते वासुदेवाय। विष्णुसहस्रनामावली। ॐ विश्वस्मै नमः। ॐ विष्णवे नमः। ॐ वषट्काराय नमः। ॐ भूतभव्यभुवत्प्रभवे नमः। ॐ भूतकृते नमः। ॐ भूतभृते नमः। ॐ भावाय नमः। ॐ भूतात्मने नमः। ॐ भूतभावनाय नमः। ॐ भूतात्मने नमः। ॐ परमात्मने नमः। ॐ मुक्तानां परमगतये नमः। ॐ अव्ययाय नमः। ॐ पुरुषाय नमः। ॐ साक्षिणे नमः। ॐ क्षेत्रज्ञाय नमः। ॐ अक्षराय नमः। ॐ योगाय नमः। ॐ योगविदां नेत्रे नमः। ॐ प्रधानपुरुषेश्वराय नमः। ॐ नारसिंहवपुषे नमः। ॐ श्रीमते नमः। ॐ केशवाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ सर्वस्मै नमः। ॐ सर्वाय नमः। ॐ शिवाय नमः। ॐ स्थाणवे नमः। ॐ भूतादये नमः। ॐ निधये अव्ययाय नमः। ॐ सम्भवाय नमः। ॐ भावनाय नमः। ॐ भद्रे नमः। ॐ प्रभवाय नमः। ॐ प्रभवे नमः। ॐ ईश्वराय नमः। ॐ स्वयंभुवे नमः। ॐ शम्भवे नमः। ॐ आदित्याय नमः। ॐ पुष्कराक्षाय नमः। ॐ महाश्वनाय नमः। ॐ अनादिनिधनाय नमः। ॐ धात्रे नमः। ॐ विधात्रे नमः। ॐ धातुरुत्तमाय नमः। ॐ अप्रमेयाय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ अमरप्रभवे नमः। ॐ विश्वकर्मणे नमः। ॐ मनवे नमः। ॐ त्वष्ट्रे नमः। ॐ स्थविष्ठाय नमः। ॐ स्थविराय ध्रुवाय नमः। ॐ अग्राय नमः। ॐ शाश्वताय नमः। ॐ कृष्णाय नमः। ॐ लोहिताक्षाय नमः। ॐ प्रतर्दनाय नमः। ॐ प्रभूताय नमः। ॐ त्रिकूपधाम्ने नमः। ॐ पवित्राय नमः। ॐ मङ्गलाय परस्मै नमः। ॐ ईशानाय नमः। ॐ प्राणदाय नमः। ॐ प्राणाय नमः। ॐ ज्येष्ठाय नमः। ॐ श्रेष्ठाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यगर्भाय नमः। ॐ भूगर्भाय नमः। ॐ माधवाय नमः। ॐ मधुसूदनाय नमः। ॐ ईश्वराय नमः। ॐ विक्रमिणे नमः। ॐ धन्विने नमः। ॐ मेधाविने नमः। ॐ विक्रमाय नमः। ॐ क्रमाय नमः। ॐ अनुत्तमाय नमः। ॐ दुरादर्शाय नमः। ॐ कृतज्ञाय नमः। ॐ कृतये नमः। ॐ आत्मवते नमः। ॐ सुरेशाय नमः। ॐ शरणाय नमः। ॐ शर्मणे नमः। ॐ विश्वरेतसे नमः। ॐ प्रजाभवाय नमः। ॐ अनहे नमः। ॐ संवत्सराय नमः। ॐ व्यालाय नमः। ॐ प्रत्ययाय नमः। ॐ सर्वदर्शनाय नमः। ॐ अजाय नमः। ॐ सर्वेश्वराय नमः। ॐ सिद्धाय नमः। ॐ सिद्धये नमः। ॐ सर्वादये नमः। ॐ अच्युताय नमः। ॐ वृषाकपये नमः। ॐ अमेयात्मने नमः। ॐ सर्वयोगविनिश्रिताय नमः। ॐ वशवे नमः। ॐ वसुमनसे नमः। ॐ सत्याय नमः। ॐ समात्मने नमः। ॐ संमिताय नमः। ॐ समाय नमः। ॐ अमोघाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ वृषकर्मणे नमः। ॐ वृषाकृतये नमः। ॐ रुद्राय नमः। ॐ बहुशीर्षे नमः। ॐ ब्रह्मर्वे नमः। ॐ विश्वयोनये नमः। ॐ शुचिश्रवसे नमः। ॐ अमृताय नमः। ॐ शाश्वतस्थाणवे नमः। ॐ वरारोहाय नमः। ॐ महातपसे नमः। ॐ सर्वगाय नमः। ॐ सर्वविद्वानवे नमः। ॐ विश्वक्सेनाय नमः। ॐ जनार्दनाय नमः। ॐ वेदाय नमः। ॐ वेदविदे नमः। ॐ अव्यङ्गाय नमः। ॐ वेदाङ्गाय नमः। ॐ वेदविदे नमः। ॐ कवये नमः। ॐ लोकादक्षाय नमः। ॐ सुरादक्षाय नमः। ॐ धर्मादक्षाय नमः। ॐ कृताकृताय नमः। ॐ चतुरात्मने नमः। ॐ चतुर्व्यूहाय नमः। ॐ चतुर्दंष्ट्राय नमः। ॐ चतुर्भुजाय नमः। ॐ राजिष्णवे नमः। ॐ भोजनाय नमः। ॐ भोत्रे नमः। ॐ सहिष्णवे नमः। ॐ जगदादिजाय नमः। ॐ अनगाय नमः। ॐ विजयाय नमः। ॐ जेत्रे नमः। ॐ विश्वयोनये नमः। ॐ पुनर्वसवे नमः। ॐ उपेन्द्राय नमः। ॐ वामनाय नमः। ॐ प्रांशवे नमः। ॐ अमोघाय नमः। ॐ शुचये नमः। ॐ ऊर्जिताय नमः। ॐ अतीन्द्राय नमः। ॐ सङ्ग्रहाय नमः। ॐ सर्गाय नमः। ॐ धृतात्मने नमः। ॐ नियमाय नमः। ॐ यमाय नमः। ॐ वेद्याय नमः। ॐ वेद्याय नमः। ॐ सदायोगिने नमः। ॐ वीरग्ने नमः। ॐ माधवाय नमः। ॐ मधवे नमः। ॐ अतीन्द्रियाय नमः। ॐ महामायाय नमः। ॐ महोत्साहाय नमः। ॐ महाबलाय नमः। ॐ महाबुधाय नमः। ॐ महावीराय नमः। ॐ महाशक्तये नमः। ॐ महाद्युतये नमः। ॐ अनिर्देश्यवपुषे नमः। ॐ श्रीमते नमः। ॐ अमेयात्मने नमः। ॐ महादृदृशे नमः। ॐ महेश्वासाय नमः। ॐ महीभद्रे नमः। ॐ श्रीनिवासाय नमः। ॐ सतां गतये नमः। ॐ अनिरुद्धाय नमः। ॐ सुरानन्दाय नमः। ॐ गोविन्दाय नमः। ॐ गोविन्दाम्पतये नमः। ॐ मरीचये नमः। ॐ दमनाय नमः। ॐ हंसाय नमः। ॐ सुपर्णाय नमः। ॐ भुजगोत्तमाय नमः। ॐ हिरण्यनाभाय नमः। ॐ सुतपसे नमः। ॐ पद्मनाभाय नमः। ॐ प्रजापतये नमः। ॐ अमृतवे नमः। ॐ सर्वदृशे नमः। ॐ सिंहाय नमः। ॐ सन्धाधृते नमः। ॐ सन्धिमते नमः। ॐ स्थिराय नमः। ॐ अजाय नमः। ॐ दुर्मसणाय नमः। ॐ शास्त्रे नमः। ॐ विश्रुतात्मने नमः। ॐ सुरारिग्ने नमः। ॐ गुरुवे नमः। ॐ गुरुतमाय नमः। ॐ धाम्ने नमः। ॐ सत्याय नमः। ॐ सत्यपराक्रमाय नमः। ॐ निमिषाय नमः। ॐ अनिमिषाय नमः। ॐ स्रग्विणे नमः। ॐ वाचस्पतये उदारधिये नमः। ॐ अग्रण्ये नमः। ॐ ग्रामण्ये नमः। ॐ श्रीमते नमः। ॐ न्यायाय नमः। ॐ नेत्रे नमः। ॐ समीरणाय नमः। ॐ सहस्रमूर्ध्ने नमः। ॐ विश्वात्मने नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपदे नमः। ॐ आवर्धनाय नमः। ॐ निवितात्मने नमः। ॐ संवृत्ताय नमः। ॐ सम्प्रमर्दनाय नमः। ॐ अहसंवर्धकाय नमः। ॐ अन्नहये नमः। ॐ अनिलाय नमः। ॐ धरणीधराय नमः। ॐ सुप्रसादाय नमः। ॐ प्रसन्नात्मने नमः। ॐ विश्वदृशे नमः। ॐ विश्वभुजे नमः। ॐ विभवे नमः। ॐ सत्कर्त्रे नमः। ॐ सत्कृताय नमः। ॐ साधवे नमः। ॐ जाह्नवे नमः। ॐ नारायणाय नमः। ॐ नराय नमः। ॐ असङ्ख्येयाय नमः। ॐ अप्रमेयात्मने नमः। ॐ विशिष्टाय नमः। ॐ शिष्टकृते नमः। ॐ शुचये नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धसङ्कल्पाय नमः। ॐ सिद्धिदाय नमः। ॐ सिद्धिसाधाय नमः। ॐ वृषाहिणे नमः। ॐ वृषभाय नमः। ॐ विष्णवे नमः। ॐ वृषपर्वणे नमः। ॐ वृषोदराय नमः। ॐ वर्धनाय नमः। ॐ वर्धमानाय नमः। ॐ विविक्ताय नमः। ॐ सुरसागराय नमः। ॐ सुभुजाय नमः। ॐ दुर्धराय नमः। ॐ वाग्मिने नमः। ॐ महेन्द्राय नमः। ॐ वसुधाय नमः। ॐ वसवे नमः। ॐ नैकरूपाय नमः। ॐ बृहद्रूपाय नमः। ॐ शिपिविष्टाय नमः। ॐ प्राकाशाय नमः। ॐ ओजस्तेजोद्युतिधराय नमः। ॐ प्रकाशात्मने नमः। ॐ प्रतापनाय नमः। ॐ हृद्धाय नमः। ॐ स्पष्टाक्षराय नमः। ॐ मन्त्राय नमः। ॐ चन्द्रांशवे नमः। ॐ भास्करद्युतये नमः। ॐ अमिताशुद्भवाय नमः। ॐ भानवे नमः। ॐ शशबिन्दवे नमः। ॐ सुरेश्वराय नमः। ॐ औषधाय नमः। ॐ जगतहेतवे नमः। ॐ सत्यधर्मपराक्रमाय नमः। ॐ भूतभव्यभवन्नाथाय नमः। ॐ पवनाय नमः। ॐ पावनाय नमः। ॐ अनलाय नमः। ॐ कामग्ने नमः। ॐ कामकृते नमः। ॐ कान्ताय नमः। ॐ कामाय नमः। ॐ कामप्रदाय नमः। ॐ प्रभवे नमः। ॐ युगादिकृते नमः। ॐ युगावर्ताय नमः। ॐ नेकमायाय नमः। ॐ महाशनाय नमः, ॐ अदृश्याय नमः, ॐ व्यक्तरूपाय नमः, ॐ सहस्रजिते नमः, ॐ अनन्तजिते नमः, ॐ इष्टाय नमः, ॐ विशिष्टाय नमः, ॐ शिष्टेष्टाय नमः, ॐ शिखण्डिने नमः, ॐ नहुषाय नमः, ॐ वृषाय नमः, ॐ क्रोधाग्ने नमः, ॐ क्रोधकृत्कर्त्रे नमः, ॐ विश्वबाहवे नमः, ॐ महीधराय नमः, ॐ अच्युताय नमः, ॐ प्रथिताय नमः, ॐ प्राणाय नमः, ॐ प्राणदाय नमः, ॐ वाशवानुजाय नमः, ॐ अपां निधये नमः, ॐ अधिष्ठानाय नमः, ॐ अप्रमत्ताय नमः, ॐ प्रतिष्ठिताय नमः, ॐ स्कन्दाय नमः, ॐ स्कन्दधराय नमः, ॐ दुर्याय नमः, ॐ वरदाय नमः, ॐ वायुवाहनाय नमः, ॐ वासुदेवाय नमः, ॐ बृहद्भानवे नमः, ॐ आदिदेवाय नमः, ॐ पुरन्दराय नमः, ॐ अशोकाय नमः, ॐ तारणाय नमः, ॐ ताराय नमः, ॐ शूराय नमः, ॐ शौरये नमः, ॐ जनेश्वराय नमः, ॐ अनुकूलाय नमः, ॐ शतावर्ताय नमः, ॐ पद्मिने नमः, ॐ पद्मनिवेक्षणाय नमः, ॐ पद्मनाभाय नमः, ॐ अरविन्दाय नमः, ॐ पद्मगर्भाय नमः, ॐ शरीरवृते नमः, ॐ महर्दये नमः, ॐ हृद्याय नमः, ॐ हृद्यात्मने नमः, ॐ महाक्षाय नमः, ॐ गरुडध्वजाय नमः, ॐ अतुलाय नमः, ॐ सर्वाय नमः, ॐ भीमाय नमः, ॐ समयज्ञाय नमः, ॐ हविर्हरये नमः, ॐ सर्वलक्षणलक्षण्याय नमः, ॐ लक्ष्मीवते नमः, ॐ समितिञ्जयाय नमः, ॐ विक्षराय नमः, ॐ रोहिताय नमः, ॐ मार्गाय नमः, ॐ हेतवे नमः, ॐ दामोदराय नमः, ॐ सहाय नमः, ॐ महीधराय नमः, ॐ महाभागाय नमः, ॐ वेगवते नमः, ॐ अमिताशनाय नमः, ॐ उद्भवाय नमः, ॐ शोभनाय नमः, ॐ देवाय नमः, ॐ श्रीगर्भाय नमः, ॐ परमेश्वराय नमः, ॐ करणाय नमः, ॐ कारणाय नमः, ॐ कर्त्रे नमः, ॐ विकर्त्रे नमः, ॐ गहनाय नमः, ॐ गुहाय नमः, ॐ व्यवसायाय नमः, ॐ व्यवस्थानाय नमः, ॐ संस्थानाय नमः, ॐ स्थानदाय नमः, ॐ ध्रुवाय नमः, ॐ प्रार्थये नमः, ॐ परमस्पष्टाय नमः, ॐ तुष्टाय नमः, ॐ पुष्टाय नमः, ॐ सुवेक्षणाय नमः, ॐ रामाय नमः, ॐ विरामाय नमः, ॐ विरजाय नमः, ॐ मार्गाय नमः, ॐ नेयाय नमः, ॐ नयाय नमः, ॐ अनयाय नमः, ॐ वीरायै नमः, ॐ शक्तिमतां श्रेष्ठायै नमः, ॐ धर्मायै नमः, ॐ धर्मविद्युत्तमायै नमः, ॐ वैकुण्ठायै नमः, ॐ पुरुषायै नमः, ॐ प्राणायै नमः, ॐ प्राणदायै नमः, ॐ प्रणवायै नमः, ॐ ऋतवे नमः, ॐ हिरण्यगर्भायै नमः, ॐ शत्रुघ्नायै नमः, ॐ व्याप्तायै नमः, ॐ वायवे नमः, ॐ अधोक्षजायै नमः, ॐ ऋतवे नमः, ॐ सुदर्शनायै नमः, ॐ कालायै नमः, ॐ परमेष्ठिने नमः, ॐ परिग्रहाय नमः, ॐ उग्राय नमः, ॐ संवत्सराय नमः, ॐ दक्षाय नमः, ॐ विश्रामाय नमः, ॐ विश्वदक्षिणाय नमः, ॐ विस्ताराय नमः, ॐ स्थावरस्थाणवे नमः, ॐ प्रमाणाय नमः, ॐ बीजमव्याय नमः, ॐ अर्थाय नमः, ॐ अनर्थाय नमः, ॐ महाकोशाय नमः, ॐ महाभोगाय नमः, ॐ महाधनाय नमः, ॐ अनिर्विण्णाय नमः, ॐ स्तविष्टाय नमः, ॐ अभुवे नमः, ॐ धर्मयूपाय नमः, ॐ महामखाय नमः, ॐ नक्षत्रनेमये नमः, ॐ नक्षत्रिणे नमः, ॐ क्षमाय नमः, ॐ क्षामाय नमः, ॐ समीहनाय नमः, ॐ यज्ञाय नमः, ॐ यज्ञाय नमः, ॐ महेज्याय नमः, ॐ क्रतवे नमः, ॐ सत्राय नमः, ॐ सतां गतये नमः, ॐ सर्वदर्शिने नमः, ॐ विमुक्तात्मने नमः, ॐ सर्वज्ञाय नमः, ॐ ज्ञानमुत्तमाय नमः, ॐ सुव्रताय नमः, ॐ सुमुखाय नमः, ॐ सूक्ष्माय नमः, ॐ सुघोषाय नमः, ॐ सुखदाय नमः, ॐ सुहृदे नमः, ॐ मनोहराय नमः, ॐ जितक्रोधाय नमः, ॐ वीरबाहवे नमः, ॐ विदारणाय नमः, ॐ स्वापनाय नमः, ॐ स्ववसाय नमः, ॐ व्यापिने नमः, ॐ नेकात्मान नमः, ॐ नेककर्मकृते नमः, ॐ वत्सराय नमः, ॐ वत्सलाय नमः, ॐ वत्सने नमः, ॐ रत्नगर्भाय नमः, ॐ धनेश्वराय नमः, ॐ धर्मगुपे नमः, ॐ धर्मकृते नमः, ॐ धर्मिणे नमः, ॐ सते नमः, ॐ असते नमः, ॐ क्षराय नमः, ॐ अक्षराय नमः, ॐ अविज्ञात्रे नमः, ॐ सहस्रांशवे नमः, ॐ विधात्रे नमः, ॐ कृतलक्षणाय नमः, ॐ गवस्तिनेमये नमः, ॐ सत्त्वस्थाय नमः, ॐ सिंहाय नमः, ॐ भूतमहेश्वराय नमः, ॐ आदिदेवाय नमः, ॐ महादेवाय नमः, ॐ देवेशाय नमः, ॐ देवहृद्गुरुवे नमः, ॐ उत्ताराय नमः, ॐ गोपतये नमः, ॐ गोप्त्रे नमः, ॐ ज्ञानगम्याय नमः, ॐ पुरातनाय नमः, ॐ शरीरभूवृते नमः, ॐ भोक्त्रे नमः, ॐ कपीन्द्राय नमः, ॐ भूरिदक्षिणाय नमः, ॐ सोमपाय नमः, ॐ अमृतपाय नमः, ॐ सोमाय नमः, ॐ पुरुजिते नमः, ॐ पुरुषोत्तमाय नमः, ॐ विनयाय नमः, ॐ जयाय नमः, ॐ सत्यसन्धाय नमः, ॐ दासाहाय नमः, ॐ सात्वतां पतये नमः, ॐ जीवाय नमः, ॐ विनीतासाक्षिणे नमः, ॐ मुकुन्दाय नमः, ॐ अमितविक्रमाय नमः, ॐ अम्बोनिधये नमः, ॐ अनन्तात्मने नमः, ॐ महोदधीशयाय नमः, ॐ अनन्तकाय नमः, ॐ अजाय नमः, ॐ महार्हाय नमः, ॐ स्वाभाव्याय नमः, ॐ जितामित्राय नमः, ॐ प्रमोदाय नमः, ॐ आनन्दाय नमः, ॐ नन्दनाय नमः, ॐ नन्दाय नमः, ॐ सत्यधर्मणे नमः, ॐ त्रिविक्रमाय नमः, ॐ महर्षिकपिलाचार्याय नमः, ॐ कृतज्ञाय नमः, ॐ मेदिनीपतये नमः, ॐ त्रिपदाय नमः, ॐ त्रिदशादक्षाय नमः, ॐ महाशृङ्गाय नमः, ॐ कृतान्तकृते नमः, ॐ महावराहाय नमः, ॐ गोविन्दाय नमः, ॐ सुसेनाय नमः, ॐ कनकाङ्गदिने नमः, ॐ गुह्याय नमः, ॐ गभीराय नमः, ॐ गहनाय नमः, ॐ गुप्ताय नमः, ॐ चक्रगदाधराय नमः, ॐ वेदसे नमः, ॐ स्वाङ्गाय नमः, ॐ अजिताय नमः, ॐ कृष्णाय नमः, ॐ दृढाय नमः, ॐ सङ्कर्षणच्युताय नमः, ॐ वरुणाय नमः, ॐ वारुणाय नमः, ॐ वृक्षाय नमः, ॐ पुष्कराक्षाय नमः, ॐ महामनसे नमः, ॐ भगवते नमः, ॐ भगग्ने नमः, ॐ आनन्दिने नमः, ॐ वनमालिने नमः, ॐ हलायुधाय नमः, ॐ आदित्याय नमः, ॐ ज्योतिरादित्याय नमः, ॐ सहिष्णुवे नमः, ॐ गतिसत्तमाय नमः, ॐ सुधन्वने नमः, ॐ खण्डपराशवे नमः, ॐ दारुणाय नमः, ॐ द्रविणप्रदाय नमः, ॐ दिवस्पृशे नमः, ॐ सर्वदृग्व्यासाय नमः, ॐ वाचस्पतये अयोनिजाय नमः, ॐ त्रिशाम्ने नमः, ॐ सामगाय नमः, ॐ साम्ने नमः, ॐ निर्वाणाय नमः, ॐ भेगजाय नमः, ॐ भिगजे नमः, ॐ सन्न्यासकृते नमः, ॐ समाय नमः, ॐ शान्ताय नमः, ॐ निष्ठाय नमः, ॐ शान्त्यै नमः, ॐ प्राण्याय नमः, ॐ सुमगाय नमः, ॐ शान्तिदाय नमः, ॐ सृष्ट्रे नमः, ॐ कुमुदाय नमः, ॐ कुबलेशाय नमः, ॐ गोहिताय नमः, ॐ गोपतये नमः, ॐ गोप्त्रे नमः, ॐ वृषभाक्षाय नमः, ॐ वृषप्रियाय नमः, ॐ अनिवर्तिने नमः, ॐ निवितात्मने नमः, ॐ संक्षेप्त्रे नमः, ॐ क्षेमकृते नमः, ॐ शिवाय नमः, ॐ श्रीवत्सवक्षे नमः, ॐ श्रीवासाय नमः, ॐ श्रीपतये नमः, ॐ श्रीमतांवराय नमः, ॐ श्रीदाय नमः, ॐ श्रीशाय नमः, ॐ श्रीनिवासाय नमः, ॐ श्रीनिधये नमः, ॐ श्रीविभावनाय नमः, ॐ श्रीधराय नमः, ॐ श्रीकराय नमः, ॐ श्रेयसे नमः, ॐ श्रीमते नमः, ॐ लोकत्रयाश्राय नमः, ॐ स्वक्षाय नमः, ॐ स्वाङ्गाय नमः, ॐ शतानन्दाय नमः, ॐ नन्द्ये नमः, ॐ ज्योतिर्गणेश्वराय नमः, ॐ विजितात्मने नमः, ॐ विधेयात्मने नमः, ॐ सत्कीर्तये नमः, ॐ छिन्नसंशयाय नमः, ॐ उदीर्णाय नमः, ॐ सर्वतच्चक्षुषे नमः, ॐ अनीशाय नमः, ॐ शाश्वतस्थिराय नमः, ॐ भूषयाय नमः, ॐ भूषणाय नमः, ॐ भूतये नमः, ॐ विशोकाय नमः, ॐ शोकनाशनाय नमः, ॐ अर्चिस्मते नमः, ॐ अर्चिताय नमः, ॐ कुम्भाय नमः, ॐ विशुद्धात्मने नमः, ॐ विशोधनाय नमः, ॐ अनिरुद्धाय नमः, ॐ अप्रतिरथाय नमः, ॐ प्रद्युम्नाय नमः, ॐ अमितविक्रमाय नमः, ॐ कालनेमिघ्ने नमः, ॐ वीराय नमः, ॐ शौरये नमः, ॐ सूर्यजनेश्वराय नमः, ॐ त्रिलोकात्मने नमः, ॐ त्रिलोकेशाय नमः, ॐ केशवाय नमः, ॐ केशिघ्ने नमः, ॐ हरये नमः, ॐ कामदेवाय नमः, ॐ कामपालाय नमः, ॐ कामिने नमः, ॐ कान्ताय नमः, ॐ कृतागमाय नमः, ॐ अनिर्देश्यवपुषे नमः, ॐ विष्णवे नमः, ॐ वीराय नमः, ॐ अनन्ताय नमः, ॐ धनञ्जयाय नमः, ॐ ब्रह्मण्याय नमः, ॐ ब्रह्मकृते नमः, ॐ ब्रह्मणे नमः, ॐ ब्राह्मणे नमः, ॐ ब्रह्मविवर्धनाय नमः, ॐ ब्रह्मविदे नमः, ॐ ब्राह्मणाय नमः, ॐ ब्रह्मिणे नमः, ॐ ब्रह्मज्ञाय नमः, ॐ ब्राह्मणप्रियाय नमः, ॐ महाक्रमाय नमः, ॐ महाकर्मणे नमः, ॐ महातेजसे नमः, ॐ महोरगाय नमः, ॐ महाक्रतवे नमः, ॐ महायज्वने नमः, ॐ महायज्ञाय नमः, ॐ महाहविषे नमः, ॐ सव्याय नमः, स्तवप्रियाय नमः, ॐ स्तोत्राय नमः, ॐ स्तुतये नमः, ॐ स्तोत्रे नमः, ॐ रणप्रियाय नमः, ॐ पूर्णाय नमः, ॐ पूरित्रे नमः, ॐ पुण्याय नमः, ॐ पुण्यकीर्तये नमः, ॐ अनामयाय नमः, ॐ मनोजवाय नमः, ॐ तीर्थकराय नमः, ॐ वशुरेतसे नमः, ॐ वशुप्रदाय नमः, ॐ वासुदेवाय नमः, ॐ वशवे नमः, ॐ वसुमनसे नमः, ॐ हविषे नमः, ॐ हविषे नमः, ॐ सद्गतये नमः, ॐ सदतये नमः, ॐ सत्तायै नमः, ॐ सद्भूतये नमः, ॐ सत्यपरायणाय नमः, ॐ सूरसेनाय नमः, ॐ यदुश्रेष्ठाय नमः, ॐ सन्निवासाय नमः, ॐ सूयामुनाय नमः, ॐ भूतावासाय नमः, ॐ वासुदेवाय नमः, ॐ सर्वासुनिलयाय नमः, ॐ अनलाय नमः, ॐ तर्पगणे नमः, ॐ दर्पदाय नमः, ॐ दृप्ताय नमः, ॐ दुराधराय नमः, ॐ अपराजिताय नमः, ॐ विश्वमूर्तये नमः, ॐ महामूर्तये नमः, ॐ दीप्तमूर्तये नमः, ॐ अमूर्तिमते नमः, ॐ अनेकमूर्तये नमः, ॐ अवक्ताय नमः, ॐ शतमूर्तये नमः, ॐ शताननाय नमः, ॐ एकस्मै नमः, ॐ नेकस्मै नमः, ॐ सवाय नमः, ॐ काय नमः, ॐ कस्मै नमः, ॐ यस्मै नमः, ॐ तस्मै नमः, ॐ पद्मनोत्तमाय नमः, ॐ लोकबन्धवे नमः, ॐ लोकनाथाय नमः, ॐ माधवाय नमः, ॐ भक्तवत्सलाय नमः, ॐ सुवर्णवर्णाय नमः, ॐ हेमाङ्गाय नमः, ॐ वराङ्गाय नमः, ॐ चन्दनागदिने नमः, ॐ वीरग्ने नमः, ॐ विस्माय नमः, ॐ शून्याय नमः, ॐ घृताशीषाय नमः, ॐ अचलाय नमः, ॐ चलाय नमः, ॐ अमानिने नमः, ॐ मानदाय नमः, ॐ मान्याय नमः, ॐ लोकस्वामिने नमः, ॐ त्रिलोकदृशे नमः, ॐ सुमेधसे नमः, ॐ मेधजाय नमः, ॐ धन्याय नमः, ॐ सत्यमेधसे नमः, ॐ धराधराय नमः, ॐ तेजोवृषाय नमः, ॐ द्युतिधराय नमः, ॐ सर्वशास्त्रपिताम्बराय नमः, ॐ प्राग्रहाय नमः, ॐ निग्रहाय नमः, ॐ व्यग्राय नमः, ॐ नैकशृङ्गाय नमः, ॐ गदाग्रजाय नमः, ॐ चतुर्मूर्तये नमः, ॐ चतुर्बाहवे नमः, ॐ चतुर्व्यूहाय नमः, ॐ चतुर्गतये नमः, ॐ चतुरात्मने नमः, ॐ चतुर्भावाय नमः, ॐ चतुर्वेदविदे नमः, ॐ एकपदे नमः, ॐ समावर्ताय नमः, ॐ निरतात्मने नमः, ॐ दुर्जाय नमः, ॐ दुरतिक्रमाय नमः, ॐ दुर्लभाय नमः, ॐ दुर्गमाय नमः, ॐ दुर्गाय नमः, ॐ दुरावासाय नमः, ॐ दुरारिग्ने नमः, ॐ शुभाङ्गाय नमः, ॐ लोकसारङ्गाय नमः, ॐ स्तन्तवे नमः, ॐ तन्तुवर्धनाय नमः, ॐ इन्द्रकर्मणे नमः, ॐ महाकर्मणे नमः, ॐ कृतकर्मणे नमः, ॐ कृतागमाय नमः, ॐ उद्भवाय नमः, ॐ सुन्दराय नमः, ॐ सुन्दाय नमः, ॐ रत्ननाभाय नमः, ॐ सुलोचनाय नमः, ॐ अर्काय नमः, ॐ वाजसनाय नमः, ॐ शृङ्गिने नमः, ॐ जयन्ताय नमः, ॐ सर्वविजयिने नमः, ॐ उद्भवाय नमः, ॐ सुवर्णबिन्दवे नमः, ॐ अक्षोभ्याय नमः, ॐ अधोक्ष्याय नमः, ॐ सर्वागीश्वराय नमः, ॐ महाहृदाय नमः, ॐ महागर्ताय नमः, ॐ महाभूताय नमः, ॐ महानिधये नमः, ॐ कुमुदाय नमः, ॐ कुन्दराय नमः, ॐ कुन्दाय नमः, ॐ प्रजन्याय नमः, ॐ पावनाय नमः, ॐ अनिलाय नमः, ॐ ऋताशाय नमः, ॐ अमृतवपुषे नमः, ॐ सर्वज्ञाय नमः, ॐ सर्वतोमुखाय नमः, ॐ सुलभाय नमः, ॐ सुव्रताय नमः, ॐ सिद्धाय नमः, ॐ शत्रुजिते नमः, ॐ शत्रुतापनाय नमः, ॐ न्यग्रोधाय नमः, ॐ उदुम्बराय नमः, ॐ अश्वत्थाय नमः, ॐ चाणूरान्ध्रनिषूदनाय नमः, ॐ सहस्राचिषे नमः, ॐ सप्तजिह्वाय नमः, ॐ सप्तैदशे नमः, ॐ सप्तवाहनाय नमः, ॐ अमूर्तये नमः, ॐ अनगाय नमः, ॐ अचिन्त्याय नमः, ॐ भयकृते नमः, ॐ भयनाशनाय नमः, ॐ अणवे नमः, ॐ प्रियते नमः, ॐ कृशाय नमः, ॐ स्थूलाय नमः, ॐ गुणवृते नमः, ॐ निर्गुणाय नमः, ॐ महते नमः, ॐ अधृताय नमः, ॐ सरिताय नमः, ॐ स्वास्याय नमः, ॐ प्रागवंशाय नमः, ॐ वंशवर्धनाय नमः, ॐ भारभृते नमः, ॐ कथिताय नमः, ॐ योगिने नमः, ॐ योगीशाय नमः, ॐ सर्वकामदाय नमः, ॐ आश्रमाय नमः, ॐ श्रमणाय नमः, ॐ क्षामाय नमः, ॐ सुपर्णाय नमः, ॐ वायुवाहनाय नमः, ॐ धनुर्धराय नमः, ॐ धनुर्वेदाय नमः, ॐ दण्डाय नमः, ॐ दमित्रे नमः, ॐ दमाय नमः, ॐ अपराजिताय नमः, ॐ सर्वसहाय नमः, ॐ नियन्त्रे नमः, ॐ नियमाय नमः, ॐ यमाय नमः, ॐ सत्त्ववते नमः, ॐ सात्विकाय नमः, ॐ सत्याय नमः, ॐ सत्यधर्मपरायणाय नमः, ॐ अभिप्रायाय नमः, ॐ प्रियार्हाय नमः, ॐ अर्हाय नमः, ॐ प्रियकृते नमः, ॐ प्रीतिवरदाय नमः, ॐ विहाय सगतये नमः, ॐ ज्योतिषे नमः, ॐ सुरुचये नमः, ॐ हुतभुजे नमः, ॐ विभवे नमः, ॐ रवये नमः, ॐ विरोचनाय नमः, ॐ सूर्याय नमः, ॐ सवित्रे नमः, ॐ रविलोचनाय नमः, ॐ अनन्ताय नमः, हुतभुजे नमः, ॐ भोक्त्रे नमः, ॐ सुखदाय नमः, ॐ नेगजाय नमः, ॐ अग्राय नमः, ॐ अनिर्विण्णाय नमः, ॐ सदामर्षिणे नमः, ॐ लोकाधिष्ठानाय नमः, ॐ अद्भुताय नमः, ॐ सनाते नमः, ॐ सनातनसनातमाय नमः, ॐ कपिलाय नमः, ॐ कपये नमः, ॐ अव्ययाय नमः, ॐ स्वस्तिदाय नमः, ॐ स्वस्तिकृते नमः, ॐ स्वस्तये नमः, ॐ स्वस्तिभुजे नमः, ॐ स्वस्तिदक्षिणाय नमः, ॐ अरुद्राय नमः, ॐ कुण्डलिने नमः, ॐ चक्रिणे नमः, ॐ विक्रमिणे नमः, ॐ ऊर्जितशासनाय नमः, ॐ शब्दातिगासहाय नमः, ॐ शब्दसहाय नमः, ॐ शिशिराय नमः, ॐ सर्वरीकराय नमः, ॐ अक्रूराय नमः, ॐ पेशलाय नमः, ॐ दक्षाय नमः, ॐ दक्षिणाय नमः, ॐ क्षमिणाम्बराय नमः, ॐ विद्वत्तमाय नमः, ॐ वीतभयाय नमः, ॐ पुण्यश्रवणकीर्तनाय नमः, ॐ उत्तारणाय नमः, ॐ दुष्कृतिघ्ने नमः, ॐ पुण्याय नमः, ॐ दुःस्वप्ननाशनाय नमः, ॐ विघ्ने नमः, ॐ रक्षणाय नमः, ॐ सद्भ्यो नमः, ॐ जीवनाय नमः, ॐ पर्यवस्थिताय नमः, ॐ अनन्तरूपाय नमः, ॐ अनन्तश्रिये नमः, ॐ जितमन्यवे नमः, ॐ भयापहाय नमः, ॐ चतुरस्राय नमः, ॐ गभीरात्मने नमः, ॐ विदिशाय नमः, ॐ व्यादिशाय नमः, ॐ दिशाय नमः, ॐ अनादये नमः, ॐ भुवो भुवे नमः, ॐ लक्ष्मे नमः, ॐ सुधीराय नमः, ॐ रुचिराङ्गदाय नमः, ॐ जननाय नमः, ॐ जन्मजन्मादये नमः, ॐ भीमाय नमः, ॐ भीमपराक्रमाय नमः, ॐ आधारनिलयाय नमः, ॐ धात्रे नमः, ॐ पुष्पहासाय नमः, ॐ प्रजागराय नमः, ॐ मृदुगाय नमः, ॐ सत्पथाचाराय नमः, ॐ प्राणदाय नमः, ॐ प्रणवाय नमः, ॐ प्राणाय नमः, ॐ प्रमाणाय नमः, ॐ प्राणनिलयाय नमः, ॐ प्राणवृते नमः, ॐ प्राणजीवाय नमः, ॐ तत्त्वाय नमः, ॐ तत्त्वविदे नमः, ॐ एकात्मने नमः, ॐ जन्ममृत्युजरातिगाय नमः, ॐ भूर्भुवस्सर्वे नमः, ॐ ताराय नमः, ॐ सवित्रे नमः, ॐ प्रपितामहाय नमः, ॐ यज्ञाय नमः, ॐ यज्ञपतये नमः, ॐ यज्वने नमः, ॐ यज्ञाङ्गाय नमः, ॐ यज्ञवाहनाय नमः, ॐ यज्ञवृते नमः, ॐ यज्ञकृते नमः, ॐ यज्ञिने नमः, ॐ यज्ञभुजे नमः, ॐ यज्ञसाधनाय नमः, ॐ यज्ञान्तकृते नमः, ॐ यज्ञगुह्याय नमः, ॐ अन्नाय नमः, ॐ अन्नादाय नमः, ॐ आत्मयोनये नमः, ॐ स्वयं जाताय नमः, ॐ वैखानाय नमः, ॐ सामगानाय नमः, ॐ देवकीनन्दनाय नमः, ॐ सृष्ट्रे नमः, ॐ चितीशाय नमः, ॐ पापनाशनाय नमः, ॐ शङ्खवृदे नमः, ॐ नन्दकिने नमः, ॐ चक्रिणे नमः, ॐ सारङ्गधन्वने नमः, ॐ गदाधराय नमः, ॐ रथाङ्गपाणे नमः, ॐ अक्षोभ्याय नमः, ॐ सर्वप्रहरणायुधाय नमः।